एव सोम मम स्वाहा। इदं गणपतये ॐ वक्रतुण्डाय हुं स्वाहा। इदं वक्रतुण्डाय ॐ वक्रतुण्डाय हुं स्वाहा। इदं वक्रतुण्डाय ॐ वक्रतुण्डाय हुं स्वाहा। इदं वक्रतुण्डाय ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् स्वाहा। इदं महागणपतये ॐ द्वादशाक्षर वासुदेव मन्त्रस्य प्रजापति ऋषिः दैवी गायत्री छन्दः भगवत वासुदेवस्य प्रीतये आज्य हवनकर्मणि विनियोगः। वन्देऽहं हीनकर्मा तव कृतकरणौ वीतबद्धौ प्रतिवितौ ध्यानं ज्ञानं च नास्ति तव चरणसेवा वर्णयेत जातमूढं पापाति कर्मजाले पतति मति सदा प्रार्थयेत दीनबन्धोः त्राहि त्राहि त्वमेवं तव पदशरणौ श्रीवासुदेव स्मरामि। भगवत वासुदेव अत्रस्तञ्जलि अवतर हविर्भाग गृहाण। ॐ नमो भगवते वासुदेवाय स्वाहा। इदं वासुदेवाय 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 ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा। इदं वासुदेवाय ॐ त्र्यम्बकैत्यसमन्त्रस्य वसिष्ठ ऋषिः अनुष्टुपछन्दः त्र्यम्बकरुद्रदेवता कपिलेश्वरदेवप्रीतये एकबाणसंख्यक आज्य हवनकर्मणि विनियोगः। आदौ कर्मं प्रसङ्गातं गळयति कलुषं मातृकुखौ स्थितगमान् वीणमुद्रामेध्यमध्ये विधयति नितरान् जाठरो जातवेदां यद् यद् वै तत्र दुःखं କାଠ ଆଣିବ? विधयति नितरां କାଠ ଆଣି ଯା ଘରୁ। शक्यते येन भगतुः क्षन्तव्यो मेऽपराधः शिव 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 भो श्रीमहादेव शम्भो कपिलेश्वर देव। अत्र स्तन्निळ्यवतर हविर्भागगृहाणम् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मुखीयमामृतात् स्वाहा। इदं कपिलेश्वरदेवाय ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मुखीयमामृतात् स्वाहा। इदं कपिलेश्वरदेवाय ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मुखीयमामृतात् स्वाहा। इदं कपिलेश्वरदेवाय ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मुखीयमामृतात् स्वाहा। इदं कपिलेश्वरदेवाय ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मुखीयमामृतात् स्वाहा। इदं कपिलेश्वरदेवाय ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मुखीयमामृतात् स्वाहा। इदं कपिलेश्वरदेवाय ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् स्वाहा। इदं कपिलेश्वरदेवाय ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि। तन्न रुद्रहं प्रचोदयात् स्वाहा। इदं कपिलेश्वर देवाय ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्न रुद्रहं प्रचोदयात् स्वाहा। इदं कपिलेश्वर देवाय ॐ अम्बे अम्बिके इत्यस्य मन्त्रस्य उत्तरनारायण ऋषि तिरुष्टुप् अम्बिका देवता पार्वती देवी होमकर्मणि विनियोगः। गौरी त्रयम्बक पत्नी पार्वती सती त्रिगुणगाने शिवे सर्वाणि त्रिपुरे भवानी वरदे रुद्राणि कात्यायिनी भीमे भैरवी चण्डी सर्ववरदे कालक्षये शूलिनी तत्पाद प्रणन्द्यनन्नमहेशां पर्ज्याकुलं पाहि मां। पार्वती देवी अत्रस्तन्निळयवतर हविर्भागगृहाणं ॐ अम्बे अम्बिके अम्बालिके नमानयति कस्सनं सास्वस्त्यशोकः सुभद्रिकं काम्पिल्यवासिनीं स्वाहा। इदं पार्वती देवी ॐ अम्बे अम्बिके अम्बालिके नमानयति कस्सनं सास्वस्त्यशोकः सुभद्रिकं काम्पिल्यवासिनीं स्वाहा। इदं पार्वती देवी ॐ अम्बे अम्बिके अम्बालिके नमानयति कस्सनं सास्वस्त्यशोकः सुभद्रिकं काम्पिल्यवासिनीं स्वाहा। इदं पार्वती देवी ॐ वनदुर्गा मन्त्रस्य अनुष्टुप् वनदुर्गा देवता हुं बीजं स्वाहा सगति ग्रामदेवती प्रीतये आज्य हवन कर्मणि विनियोग ध्यानं ॐ कालाभ्राभङ्कटाघ्यैररिकुलभयदां मौलिबद्धेन्दुरेखां शङ्खं चक्रं कृपाणं त्रिशिखमपि करये ऋतुवहन्तीं त्रिनेत्रां सिंहं स्कन्धातिरूढां त्रिभुवनमखिलं तेजसा पूरयन्ती ध्यायेत दुर्गां जयाख्यां त्रिदश परिवृतां सेवितां सिद्धिकामयी मा दुर्गा देवी अत्रस्तन्निळवतर हविर्भागगृहाणं ॐ तिष्ठ पुरुषिं किंशोपीसिं भयमें समुपस्थितं यदि शक्यमशक्यं हुं दुर्गे हुं दुर्गे भगवती समय स्वाहा। इदं दुर्गा देव्यैः ॐ उत्तिष्ठ पुरुषिं किंशोपीसिं भयमेन समुपस्थितं यदि शक्यमशक्यं हुं दुर्गे भगवती समय स्वाहा। इदं दुर्गायै ॐ उत्तिष्ठ पुरुषिं किंशोपीसिं भयमेन समुपस्थितं यदि शक्यमशक्यं हुं दुर्गे भगवती समय स्वाहा। इदं दुर्गा देव्यै ॐ उत्तिष्ठ पुरुषिं किंशोपीसिं भयमेन समुपस्थितं यदि शक्यमशक्यं हुं दुर्गे भगवती समय स्वाहा। इदं दुर्गा देव्यै ॐ उत्तिष्ठ पुरुषिं किंशोपीसिं भयमेन समुपस्थितं यदि शक्यमशक्यं हुं दुर्गे भगवती समय स्वाहा। इदं दुर्गा देव्यै पाइबनि काठ ॐ उत्तिष्ठ पुरुषिं किंशोपीसिं भयमेन समुपस्थितं यदि शक्यमशक्यं हुं दुर्गे भगवती समय स्वाहा। इदं दुर्गायै ॐ उत्तिष्ठ पुरुषिं किंशोपीसिं भयमेन समुपस्थितं यदि शक्यमशक्यं हुं दुर्गे भगवती समय स्वाहा। इदं दुर्गा देवी ॐ उत्तिष्ठ पुरुषिं किंशोपीसिं भयमेन समुपस्थितं यदि शक्यमशक्यं हुं दुर्गे भगवती समय स्वाहा। इदं दुर्गा देवी ॐ उत्तिष्ठ पुरुषिं किंशोपीसिं भयमेन समुपस्थितं यदि शक्यमशक्यं हुं दुर्गे भगवती समय स्वाहा। इदं दुर्गा देवी ॐ उत्तिष्ठ पुरुषिं किंशोपीसिं भयमेन समुपस्थितं यदि शक्यमशक्यं हुं दुर्गे भगवती समय स्वाहा। इदं दुर्गा देवी ॐ उत्तिष्ठ पुरुषिं किंशोपीसिं भयमेन समुपस्थितं यदि शक्यमशक्यं हुं दुर्गे भगवती समय स्वाहा। इदं दुर्गादिव्यं ओम तिष्ठ पुरुषिं किं स्ववीशं भयमेङ समुपस्थितं यदि शक्यमशक्यं हुं दुर्गे भगवती समय स्वाहा। इदं दुर्गादिव्यं ओम तिष्ठ पुरुषिं किं स्ववीशं भयमेङ समुपस्थितं यदि शक्यमशक्यं हुं दुर्गे भगवती समय स्वाहा। इदं दुर्गादिव्यं ओम तिष्ठ पुरुषिं किं स्ववीशं भयमेङ समुपस्थितं यदि शक्यमशक्यं हुं दुर्गे भगवती समय स्वाहा। इदं दुर्गायै चञ्चल्यारुणलोचनाञ्चितकृपा चन्द्रार्कचूडामणि चारुस्मेरमुखाङ्गचराचरजगत् संरक्षणी शतपदां चञ्चलचम्पकनासिकाग्रविरस मुक्तामणि रञ्जिता श्रीशैलस्थलवासिनीं भगवती श्रीमातरं भावये। भोग ओं ह्रीं सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मझिगी मनुष्य मत प्रसादेन भविष्यति न संशय स्वाहा। इदं दुर्गादेवी ओं ह्रीं सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्य मत प्रसादेन भविष्यति न संशयः स्वाहा। इदं दुर्गादेवी ओं ह्रीं सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्य मत प्रसादेन भविष्यति न संशयः स्वाहा। इदं ग्रामदेवती दुर्गादेवी ओं ह्रीं सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्य मत प्रसादेन भविष्यति न संशयः स्वाहा। इदं दुर्गादेवी ओं ह्रीं सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्य मत प्रसादेन भविष्यति न संशयः स्वाहा। इदं दुर्गादेवी ओं ह्रीं सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्य मत प्रसादेन भविष्यति न संशयः स्वाहा। इदं दुर्गादेवी ओं ह्रीं सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्य मत प्रसादेन भविष्यति न संशयः स्वाहा। इदं दुर्गायै ओं सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्य मत प्रसादेन भविष्यति न संशयः स्वाहा। इदं दुर्गादेवी ओं ह्रीं सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्य मत प्रसादेन भविष्यति न संशयः स्वाहा। इदं दुर्गादेवी ओं ह्रीं सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्य मत प्रसादेन भविष्यति न संशयः स्वाहा। इदं दुर्गादेवी ओं ह्रीं सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्य मत प्रसादेन भविष्यति न संशयः स्वाहा। इदं दुर्गादेवी ओं ह्रीं सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्य मत प्रसादेन भविष्यति न संशयः स्वाहा। इदं दुर्गादेवी ओं ह्रीं सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्य मत प्रसादेन भविष्यति न संशयः स्वाहा। इदं दुर्गादेवी ओं ह्रीं सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्य मत प्रसादेन भविष्यति न संशयः स्वाहा। इदं दुर्गादेवी ओं ह्रीं सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्य मत प्रसादेन भविष्यति न संशयः स्वाहा। इदं दुर्गादेवी ओं ह्रीं सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्य मत प्रसादेन भविष्यति न संशयः स्वाहा। इदं दुर्गादेवी ओं ह्रीं सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः। मनुष्यमतप्रसादेन भविष्यति न संशय स्वाहा। इदं दुर्गादेव्यै ॐ महादेव्यै विद्महे दुर्गायै धीमहि तन्नो देवी प्रचोदयात् स्वाहा। इदं दुर्गादेव्यै ॐ कात्यायनै च विद्महे कन्याकुमार्यै धीमहि तन्नो दुर्गा प्रचोदयात् स्वाहा। इदं भगवती देव्यै ॐ महादेवी विद्महे दुर्गायै धीमहि तन्नो देवी प्रचोदयात् स्वाहा। इदं ग्रामदेवती दुर्गा देवी ॐ अस्य श्री दक्षिणकालिका मन्त्रस्य भैरव ऋषिः उष्णिकछन्दमा दक्षिणकालिका देवी प्रीतये एकबाणसंख्यक आज्य हवनकर्मणि विनियोगः। मेघाङ्गी विगताम्बरा सब शिवा रापां त्रिनेत्रा परा कर्णालम्बित बाणयुग्म भयदा मुण्डं स्रजा मालिनी वामाद्वर्धकराम्बुजे नरशिर खड्गञ्च सभ्येतरे दानाभीतिविमुक्तकेशनिचया वन्दे सदा कालिका दक्षिणकालिका देवी। अत्रस्थण्डिळि अवतर हविर्भाग गृहाणं आजुड़ भोग पकाई दिଅ। ओम क्रीं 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 ह्रीं ह्रीं हुं हुं दक्षिणकालिके क्रीं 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 ह्रीं ह्रीं हुं हुं स्वाहा। इदं दक्षिणकालिकायै ॐ क्रीं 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 ह्रीं ह्रीं हुं हुं दक्षिणकालिके क्रीं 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 ह्रीं ह्रीं हुं हुं स्वाहा। इदं दक्षिणकालिकायै ॐ क्रीं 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 ह्रीं ह्रीं हुं हुं दक्षिणकालिके क्रीं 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 ह्रीं ह्रीं हुं हुं स्वाहा। इदं दक्षिणकालिकायै ॐ क्रीं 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 ह्रीं ह्रीं हुं हुं दक्षिणकालिके क्रीं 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 ह्रीं ह्रीं हुं हुं स्वाहा। इदं दक्षिणकालिकायै ॐ क्रीं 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 ह्रीं ह्रीं हुं हुं दक्षिणकालिके क्रीं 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 ह्रीं ह्रीं हुं हुं स्वाहा। इदं दक्षिणकालिकायै ॐ दक्षिणकालिकायै विद्महे संसानवासिन्यै धीमहि तन्नो घोरे प्रचोदयात् स्वाहा। इदं दक्षिणकालिकायै ॐ क्रीं महाकालिकायै स्वाहा। इदं महाकालिकायै ॐ एकाग्रि नवाग्रि चामुण्डा मन्त्रस्य ब्रह्मा विष्णु रुद्रारुषयः गायत्री सुनिकानुष्टुप् महाकाली महालक्ष्मी महा सरस्वती स्वरूपा नारायणी देवी प्रीतये एकबाण संख्यक आज्य हवन कर्मणि विनियोगः। वन्दे देवी सुरेश्वरी भगवती वन्दे जगत जननी वन्दे त्रिपुरमोहिनी त्रिनयनी वन्दे च नारायणी वन्दे शुम्भ निशुम्भ ध्वंसनगरी पाशाङ्कुशाधारिणी वन्दे शैलसुता असुरदलिनी होमार्थमागच्छतु। महाकाली महालक्ष्मी महासरस्वती स्वरूपा नारायणी देवी अग्नि अत्रस्थण्डिळि अवतर हविर्भाग गृहाणं ॐ ऐं ह्रीं क्लीं चामुण्डायै विचे स्वाहा। इदं नारायणी देवी ॐ ऐं ह्रीं क्लीं चामुण्डायै विचे स्वाहा। इदं नारायणी देवी ॐ ऐं ह्रीं क्लीं चामुण्डायै विचे स्वाहा। इदं नारायणी देवी ॐ ऐं ह्रीं क्लीं चामुण्डायै विचे स्वाहा। इदं नारायणी देवी ॐ ऐं ह्रीं क्लीं चामुण्डायै विचे स्वाहा। इदं नारायणी देवी ॐ ह्रीं शरणागतदीनार्त परित्राणं परायणे सर्वस्यार्ति हरिदेवी नारायणी नमोस्तुते स्वाहा। इदं नारायणी देवी ॐ ह्रीं शरणागतदीनार्त परित्राणं परायणे सर्वस्यार्ति हरिदेवी नारायणी नमोस्तुते स्वाहा। इदं नारायणी देवी ॐ ह्रीं शरणागतदीनार्त परित्राणं परायणे। सर्वस्यार्ति हरे देवी नारायणी नमोस्तुते स्वाहा। इदं नारायणी दिव्यै। ओम ह्रीं सर्वमंगलमांगल्ये शिवे सर्वार्थसाधिके शरण्येन्द्रयम्बके गौरी नारायणी नमोस्तुते स्वाहा। इदं नारायणी दिव्यै। ओम ह्रीं सर्वमंगलमांगल्ये शिवे सर्वार्थसाधिके शरण्येन्द्रयम्बके गौरी नारायणी नमोस्तुते स्वाहा। इदं नारायणी दिव्यै। ओम ह्रीं सर्वमंगलमांगल्ये शिवे सर्वार्थसाधिके शरण्येन्द्रयम्बके गौरी नारायणी नमोस्तुते स्वाहा। इदं नारायणी दिव्यै। ओम ह्रीं सृष्टि स्थिति विनाशानं शक्तिभूते सनातने गुणाश्रये गुणमये नारायणी नमोस्तुते स्वाहा। इदं नारायणी दिव्यै। ओम ह्रीं सृष्टि स्थिति विनाशानं शक्तिभूते सनातने गुणाश्रये गुणमये नारायणी नमोस्तुते स्वाहा। इदं नारायणी दिव्यै। ओम ह्रीं सृष्टि स्थिति विनाशानं शक्तिभूते सनातने गुणाश्रये गुणमये नारायणी नमोस्तुते स्वाहा। इदं नारायणी दिव्यै। ओम महालक्ष्मी विद्यसमन्त्रस्य गुरुगुरुषिः निपुर्तचन्द अन्नदात्री महालक्ष्मी देवी प्रीतये एकबाणसंख्यक आज्य हवनकर्मणि विनियोगः। लक्ष्मीं क्षीरसमुद्रराजतनया श्रीरङ्गाधामेश्वरी दासीभूत समस्त देववनिता लैकैकदीपाङ्कुरः। श्रीमन्मन्दकटाक्षलबध विभव ब्रह्मेन्द्र गङ्गाधरां तां त्रैलोक्य कुटुम्बिनी सरसिजा वन्दे मुकुन्द प्रियां महालक्ष्मी देवी। अत्रस्तन्निळे अवतर हविर्भाग गृहाणं। ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसिद्ध प्रसिद्ध श्रीं ह्रीं श्रीं महालक्ष्मी स्वाहा। इदं महालक्ष्मी देवी। ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसिद्ध प्रसिद्ध श्रीं ह्रीं श्रीं महालक्ष्मी स्वाहा। इदं महालक्ष्मी देवी। ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसिद्ध प्रसिद्ध श्रीं ह्रीं श्रीं महालक्ष्मी स्वाहा। इदं महालक्ष्मी देवी। ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसिद्ध प्रसिद्ध श्रीं ह्रीं श्रीं महालक्ष्मी स्वाहा। इदं महालक्ष्मी देवी। ओम श्रीं ह्रीं श्रीं कमले कमलालये प्रसिद्ध प्रसिद्ध श्रीं ह्रीं श्रीं महालक्ष्मी स्वाहा। इदं महालक्ष्मी देवी। ओम महालक्ष्मीं च विद्महे विष्णुपत्नीं च धीमहि तन्नो लक्ष्मीं प्रचोदयात् स्वाहा। इदं महालक्ष्मी देवी। ओम पावकानैत्यसमन्त्रस्य मधुसन्दऋषि गायत्री छन्दः महासरस्वती देवी प्रीतये आज्य हवनकर्मणि विनियोगः। शुक्लां ब्रह्म विचार सार परमा माद्या जगत व्यापिनी वीणा पुस्तक धारिणी अभयदा जाड्यान्धकारापहां। हस्ते स्वस्तिकमालिकां विदधति पद्मासने संस्थितां वन्दे तां परमेश्वरी भगवती बुद्धिप्रदा शारदाम्। ॐ पावकानं सरस्वती वाजिर्विवाजिनिवतीं यज्ञं वष्टुधियावसुः स्वाहा। इदं महासरस्वती देवीं। ॐ पावकानं सरस्वती वाजिर्विवाजिनिवती यज्ञं वष्टुधियावसुः स्वाहा। इदं महासरस्वतीं। ॐ पावकानं सरस्वतीर्वाजिर्विवाजिनिवतीं यज्ञं वष्टुधियावसुः स्वाहा। इदं महासरस्वती। ओम अष्टादशाक्षर गोपाल मन्त्रस्य भगवान् नारद ऋषि दैवी गायत्री छन्दः पतित पावन देव प्रीत एकबाण संख्यक आज्य हवन कर्मणि विनियोगः। वरापीडाभिरामं मृगमदतिलकं कुन्तलाक्रान्तगण्डं पञ्जाक्षं कम्बुकण्ठं स्मितसुभगमुखं स्वाधरे न्यस्तवेणुं श्यामं स्वाङ्गं त्रिभङ्गं रविकरवसनं भूषणं वैजयन्त्या वन्दे वृन्दावनस्थं युवती शतवृतं ब्रह्मगोपालवेश पतित पावन देव अत्र स्तण्डिळे अवतर हविर्भागगृहाणं ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय स्वाहा इदं पतित पावनाय। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय स्वाहा इदं पतित पावन देवाय। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय स्वाहा इदं पतित पावन देवाय। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय स्वाहा इदं पतित पावन देवाय। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय स्वाहा इदं पतित पावनाय। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय स्वाहा इदं दधिवामनाय। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय स्वाहा इदं दधिवामनदेवाय। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय स्वाहा इदं दधिवामनदेवाय। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय स्वाहा इदं वृन्दावनचन्द्रदेवाय। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय स्वाहा इदं गोपीनाथदेवाय। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय स्वाहा इदं राधाकान्तदेवाय। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय स्वाहा इदं जगत्रमोहनदेवाय। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय स्वाहा इदं मदनमोहनदेवाय। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय स्वाहा इदं राधामोहनदेवाय। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय स्वाहा इदं साक्षी गोपीनाथाय। ॐ रां राधिकायै स्वाहा इदं राधिकायै। ॐ नमो भगवते वासुदेवाय स्वाहा इदं बलभद्रदेवाय। ॐ तद्विष्णोः परमं पदं सदा पश्यन्ति सूरयः दिविव चक्षुराततं स्वाहा इदं परं ब्रह्म जगन्नाथदेवाय। ॐ तद्विष्णोः परमं पदं सदा पश्यन्ति सूरयः दिविव चक्षुराततं स्वाहा इदं शालग्रामशिलाचन्द्राय। ॐ तद्विष्णोः परमं पदं सदा पश्यन्ति सूरयः दिविव चक्षुराततं स्वाहा इदं जगन्नाथदेवाय। ॐ ह्रीं सुभद्रायै स्वाहा इदं सुभद्रादेव्यै। ॐ सहस्रार हुं फट् स्वाहा इदं सुदर्शनचक्राय। ॐ घृणिसूर्यादित्यः स्वाहा इदं सूर्यनारायणाय। ॐ आकृष्णेन रजसां वर्तमानं निवेशयन्नमृतमर्त्यञ्जं हिरण्येन सवितारथेन देवजाति भुवनानि पश्यन् स्वाहा इदं विरञ्चि नारायणाय। ॐ दिवाकराय विद्महे प्रभाकराय धीमहि तन्नो सूर्यः प्रचोदयात् स्वाहा इदं रविमहाग्रहाय। ॐ निशाकराय विद्महे क्षपाकराय धीमहि तन्नश्चन्द्र प्रचोदयात् स्वाहा इदं चन्द्रमहाग्रहाय। ॐ अंगारकाय विद्महे भूमिपुत्राय धीमहि तन्नो भौम प्रचोदयात् स्वाहा इदं मंगलमहाग्रहाय। ॐ रोहिण्याय विद्महे विदुसुताय धीमहि तन्नो बुध प्रचोदयात् स्वाहा इदं बुद्धमहाग्रहाय। ॐ आङ्गिरसाय विद्महे सुराचार्याय धीमहि ତନ୍ନୋ ଜୀବ ପ୍ରଚୋଦୟାତ ସ୍ୱାହା। ଇଦಂ ବୃହସ୍ପତି ମହାଗ୍ରହାୟ ଓಂ ଔଷନସାୟ ବିଦ୍ମହେ ଭୃଗୁପୁତ୍ରାୟ ଧୀମହି ତନ୍ନୋ ଶୁକ୍ର ପ୍ରଚୋଦୟାତ ସ୍ୱାହା। ଇଦं ଶୁକ୍ର ମହାଗ୍ରହାୟ ଓಂ ସନ୍ନୋ ଦେବୀରଭୀଷ୍ଟୟः आपो भवन्तु पीतये संयुरभिस्रवन्तु नः स्वाहा। इदं शनैश्चर महाग्रहाय ॐ सन्नो देवीरभीष्टयः आपो भवन्तु पीतये संयुरभिस्रवन्तु नः स्वाहा। इदं शनैश्चर महाग्रहाय ॐ सन्नो देवीरभीष्टयः आपो भवन्तु पीतये संयुरभिस्रवन्तु नः स्वाहा। इदं शनैश्चर महाग्रहाय ॐ सन्नो देवीरभीष्टयः आपो भवन्तु पीतये संयुरभिस्रवन्तु नः स्वाहा। इदं शनैश्चर महाग्रहाय ॐ सन्नो देवीरभीष्टयः आपो भवन्तु पीतये संयुरभिस्रवन्तु नः स्वाहा। इदं शनैश्चर महाग्रहाय ॐ शनैश्चराय विद्महे सूर्यपुत्राय धीमहि तन्न सौरि प्रचोदयात् स्वाहा। इदं शनैश्चर महाग्रहाय ॐ शनैश्चराय विद्महे सूर्यपुत्राय धीमहि तन्न सौरि प्रचोदयात् स्वाहा। इदं शनैश्चर महाग्रहाय ॐ शनैश्चराय विद्महे सूर्यपुत्राय धीमहि तन्न सौरि प्रचोदयात् स्वाहा। इदं शनैश्चर महाग्रहाय ॐ विद्युदाय विद्महे सिंहेयाय धीमहि तन्नो राहु प्रचोदयात् स्वाहा। इदं राहवे ॐ धूम्रासनाय विद्महे धूम्रवर्णाय धीमहि तन्नो केतु प्रचोदयात् स्वाहा। इदं केतुभ्यः ॐ आकृष्णेन रजसां वर्तमानं निवेशयन्नमृतमर्त्यञ्चं हिरण्येन सवितारथेन देवजाति भुवनानि पश्यन् स्वाहा। इदं साधिदैवत प्रत्यदैवतेन आदित्यादि नवग्रहेभ्य साधिदैवत प्रत्यदैवत नरभ्यादि नवग्रहेभ्य होमे सन्तुष्टो भव। अग्निनारायण होमे सन्तुष्टो भव। अस्माकं वरदो भव यजमानस्य सर्वारिष्टस्यान्तिर्भवः। ॐ भूर्भुवः स्वः तस्य वितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। इदं गायत्री दिव्ये ॐ भूर्भुवः स्वः तस्य वितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। इदं गायत्री दिव्ये ॐ भूर्भुवः स्वः तस्य वितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। इदं गायत्री दिव्ये ॐ भूर्भुवः स्वः तस्य वितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। इदं गायत्री दिव्ये ॐ भूर्भुवः स्वः तस्य वितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। इदं सवित्रे ॐ महाकाली महालक्ष्मी महासरस्वती स्वाहा। इदं त्रिमूर्तये ॐ गायत्री सावित्री सरस्वती दिव्ये स्वाहा। इदं गायत्री सावित्री शूरायै ॐ ब्रह्मा विष्णु महेश्वराय स्वाहा। इदं त्रिनाथदेवाय ॐ नमो नारायणाय स्वाहा। इदं नारायणाय ॐ श्रीं स्वाहा। इदं महालक्ष्मी दिव्ये ॐ ह्रीं ह्रीं श्रीं श्रीं लक्ष्मीनारायणाभ्यां स्वाहा। इदं लक्ष्मीनारायणाभ्यां ॐ ह्रीं ह्रीं श्रीं श्रीं लक्ष्मीनारायणाभ्यां स्वाहा। इदं लक्ष्मीनारायणाभ्यां ॐ ह्रीं ह्रीं श्रीं श्रीं लक्ष्मीनारायणाभ्यां स्वाहा। इदं लक्ष्मीनारायणाभ्यां ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वोतमुखं नृसिंहं भीषणं भद्रं मृत्युर्मृत्युं नमाम्यहं स्वाहा। इदं नृसिंहाय ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वोतमुखं नृसिंहं भीषणं भद्रं मृत्युर्मृत्युं नमाम्यहं स्वाहा। इदं नृसिंहाय। ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वोतमुखं नृसिंहं भीषणं भद्रं मृत्युर्मृत्युं नमाम्यहं स्वाहा। इदं नृसिंहाय। ॐ श्रीं ख्रं स्वाहा। इदं लक्ष्मी नृसिंहाभ्यां। ॐ ह्रीं क्लीं दुर्गा माधवाभ्यां स्वाहा। इदं दुर्गा माधवाभ्यां। ॐ रां रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः। रां रामाय नमः स्वाहा। इदं रघुनाथदेवाय। ॐ सिंह सीतादेव्यै स्वाहा। इदं सीतादेव्यै। ॐ लं लक्ष्मणाय स्वाहा। इदं लक्ष्मणाय। ॐ नमो भगवते आञ्जनेयाय महाबलाय हुं हनुमते स्वाहा। इदं हनुमते। ॐ हं हनुमते रुद्रात्मकाय हुं फट् स्वाहा। इदं हनुमन्तये। ॐ ह्रीं स्त्रीं हुं फट् स्वाहा उग्रतारादेव्यै। ॐ ह्रीं ह्रां ह्रूं नमस्तारिणि सकलदुस्तर तार्य तार्य स्वाहा। इदं तारिणि दिव्यै। ॐ ह्रीं देहि सौभाग्यमारोग्यं देहि मे परमं सुखं रूपं देहि जयं देहि यशो देहि दिशो जयि स्वाहा। इदं सिंहेश्वरी दिव्यै। ॐ ह्रीं भगवती दिव्यै स्वाहा। इदं भगवती दिव्यै। ॐ ह्रीं मङ्गलायै स्वाहा। इदं मङ्गलादिव्यै। ॐ ह्रीं वाट्टमङ्गलायै स्वाहा। इदं वाट्टमङ्गलायै। ॐ ह्रीं भुवनेश्वर्यै स्वाहा। इदं भुवनेश्वर्यै। ॐ ह्रीं हरचण्डी स्वाहा। इदं हरचण्डी दिव्यै। ॐ ह्रीं डोमणि दिव्यै स्वाहा। इदं डोमणि दिव्यै। ॐ सर्वेभ्यो देवेभ्यः सर्वाभ्यो देवीभ्यो स्वाहा। इदं सर्वेभ्यो देवेभ्यः सर्वाभ्यो देवीभ्यः। ଭୋଗ ଫୋଗ ସବୁ ଛଡ଼େଇ ଦିଅ, ପୂଜା କରିଦେବା। ନଡ଼ିଆ ହେଇଯାଇଛି, କଦଳୀ। ଏ ଆଗକୁ ଦଉନ ଏଇଠିକି। ଖାଲି ନଡ଼ିଆ ଫଟେଇ ହବ, ନଡ଼ିଆ ଫଟେଇ ଦିଅ। ନଡ଼ିଆ ଫଟା, ଘଣ୍ଟ ଭଜା।